क्षेत्रे कुरुक्षेत्रे समवेतायुयुत्समः मामकाः पाण्डवा चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं न्यूनं दुर्योधनस्तथा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाचार्यममतिं च मुं यूढं द्रुपदपुत्रेण तव शिष्ये मतीमताम् अत्र सुरामये श्वासा भीमार्जुनसमायुधि विविधानो विभातच्च द्रुपदच्च महारथः तिष्ठकेति चेनितानः काशीराजस्य वीरवान् पुरजित् कुञ्चिभोजश्च सैबच्च नरपुङ्गवः युडामन्युच्च विक्रान्त उत्तमौचार्य वीरवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्टाय तानि बौद्धविजोत्तमा नायकमाम सैन्यस्य सञ्जातं ब्रमीमिते भवान् भीष्मश्च कर्मस्य कृपश्च सन्धिं जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदत्ते त्वक्तजीविताः नानासहस्रप्राणनाः सन्देयुक्ता विशारदाः अपर्याप्तं ततस्माकं बलं भीष्माभिरक्षितं पर्याप्तं ततमे तेषां बलं भीमाभिरक्षितम् अनयेषु च सर्वेषु यदा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जयन् हर्षं कुरुवृत्ता पितामहः सिंहनादं विनज्योत्से శంఖం దద్మో ప్రతాపవాన్. ధన్యవాదాలు. అందరికీ కృష్ణాష్టమి శుభాకాంక్షలు.